च संन्यासं कर्मणां कृष्ण पुनर्यगं संशचि श्रेयो यतयारेकं तत् मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच संन्यासो कर्मयोगश्च निःश्रेयो साकरो उभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते ज्ञेयो स नित्यो संन्यासी जनादेष्टिना काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्ध्यात् प्रमुच्यते सांख्यो योगौ पृथक् बाला प्रवदन्ति न पण्डिताः एकोऽप्यस्थितो सम्यक् उभयोर्विन्दते फलं यत्साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुमयगतः योगो युक्तो मुनिर्ब्रह्मो न चिरेणाधिगच्छति योगो युक्तो विशुद्धो आत्मा विजितो आत्मा जितेन्द्रियः सर्वभूतात्मो भूतात्मा कुर्वन्नपि न लिप्यते न एव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रान् अश्नन् गच्छन् स्वपन् श्वसन् प्रलापन् विसृजन् गृह्णान् उन्मिषन् निमिषन् अपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्ते इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रम् इवोऽम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिन कर्म कुर्वन्ति सङ्गं त्यक्त्वा आत्मशुद्धये युक्तो कर्मफलं त्यक्त्वा शान्तिराप्नोति नैष्ठिकीम् अयुक्तो कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा संन्यस्ते वशी न बोधारे पुरे देहि न एव कुर्वन् न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलं संयोगं स्वभावस्तु प्रवर्तते न आत्ते कस्यचित् पापं न च एव सुकृतं विभुः अज्ञानेन आवृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तत् ज्ञानं येषां नशितमात्मनः तेषाम् आदित्यवत् ज्ञानं प्रकाशयति तत्परम् तद्बुद्धयो तदात्मानं तत्निष्ठा तत्परायणाः गच्छन्ति पुनरावृत्तिं ज्ञानो निर्धूतो कल्मषाः विद्या विनयसम्पन्ने ब्राह्मणे गविहस्तिनि शूनि च एव पाके पण्डिता समदर्शिनः इहो एव तैरजितो सर्गो येषां साम्यो स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः न प्रोहिष्यत् प्रियं प्राप्यो न उद्वेजेत् प्राप्यो च अप्रियम् स्थिरो बुद्धिर्यसङ्मूढो ब्रह्मविदो ब्रह्मणि स्थितः बाह्यस्पर्शेषु अशक्तो आत्मा विन्दति आत्मनि यत् सुखं स ब्रह्मयोगयुक्तो आत्मा
सुखमक्षयमश्नुते जे हि संस्पर्शजा भोगा दुःखो यो नयो एव ते आदि अन्तवन्त कौन्तेयो न तेषु रमते बुधः शक्नोति ह्यो एव जासोरं प्राक्शरीरो विमक्षणात् कामक्रोधोद्भवं वेगं सयुक्तो सा सुखी नरः जन्तो सुखोऽन्तरारामो तथान्तर्ज्योतिरेव जः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयसिनकल्मषाः छिन्नद्वैधा च तत्मानो सर्वभूतो हिते रतः कामक्रोधो वियुक्तानां ज्योतिनां यतसेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितो आत्मनां स्पर्शान् कृत्वा बहिर्बाह्यं चक्षुष एव अन्तरे भ्रवः प्राणापानौ समौ कृत्वा नासाभ्यन्तरसारिणौ जतीन्द्रियो मनोबुद्धि मुनिर्मोक्षपरायणः विगतो इच्छा भय क्रोधो ज सदा मुक्तो एव सः भोक्तारं जजनतापोषं सर्वलोको महेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमिच्छति इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे संन्यासो योगो नाम पञ्चमोऽध्यायः। ॐ शान्ति।